नामपदानां विषये वयं किञ्चित् पठितवन्तः तृतीयाविभक्तिरूपाणि। पुनः तत्र प्रवेशनात् पूर्वं सर्वनामपदानां कीदृश परिवर्तनं भवति इति एकवारं पश्यामः। सर्वनामपदं वयं जानीमः, सः दूरे तिष्ठति एकः सः, तेन, सः तु प्रथमाविभक्तिमध्ये अस्ति, तेन इति तृतीयाविभक्ति। अध्यापकः केन सह भाषणं करोति? अध्यापकः तेन सह भाषणं करोति। एकः पुरुषः दूरे अस्ति, तेन सह, तेन सः प्रथमाविभक्ति, तं द्वितीयाविभक्ति, तेन इति तृतीयाविभक्तिरूपं भवति। अनन्तरं किं केन, कः भवति? किं शब्दस्य एव रूपं, किं शब्दः एव आधारभूतविषयः। किं शब्दस्य पुल्लिङ्गे कः भवति, स्त्रीलिङ्गे का भवति, नपुंसकलिङ्गे किं भवति। अतः कः इति सर्वनामपदस्य प्रथमाविभक्ति पुल्लिङ्गे रूपं, तदेव तृतीयाविभक्तिमध्ये एकवचने केन, केन सह भाषणं करोति? बालकेन सह भाषणं करोति, केन सह, पुल्लिङ्गे भवितव्यं, पुल्लिङ्गरूपं केन। अनन्तरं स्त्रीलिङ्गे सा, अनन्तरं अत्र पुल्लिङ्गे समीपे भवति चेत् एषः एतेन, केन सह भाषणं करोति? एतेन सह। एषः प्रथमाविभक्ति एकवचने, एतेन, एतेन, केन समानमेव, केन अत्र एतेन सह, केन तु एकमेव रूपं केन, किन्तु तेन भवति, एतेन भवति पुल्लिङ्गे। अनन्तरं स्त्रीलिङ्गे तया, स्त्रीलिङ्गे तया भवति, सा, सा तत्र दूरे तिष्ठति, तया सह मम सहोदरी भाषणं करोति, तया सह। सा प्रथमाविभक्ति एकवचनं, तया तृतीयाविभक्ति एकवचनं, तया, तया सह। समीपे भवति चेत् एषा, अत्र अस्ति, एतया सह अहं भाषणं करोमि, एषा एतया रूपद्वयं, सा तया भवति, एषा एतया भवति, सर्वम् एकवचनं स्त्रीलिङ्गे। आकारान्तस्त्रीलिङ्गे भवतु, ईकारान्तस्त्रीलिङ्गे भवतु, सर्वनामपदम् इति कारणात् सा एव, सा बालिका, सा गृहिणी, अतः तया सह, तया सह, अत्रापि एतया सह। अनन्तरं नपुंसकलिङ्गं, नपुंसकलिङ्गे पुल्लिङ्गवत् भवति, तत्, तत् मित्रम् अथवा तत् मित्रं, नपुंसकलिङ्गम् इति कारणं मित्रं, तेन सह भाषणं करोति, तत् तेन। अनन्तरम् एतत् एतेन, एतत् एतेन, पुल्लिङ्गवत् भवति, तृतीयरूपम् अत्र नपुंसकलिङ्गे। पुनः इदानीं वयं अत्र नामपदमध्ये प्रवेशं कुर्मः। अहम् उक्तवान्, पूर्वं वयम् अकारान्तं दृष्टवन्तः। अकारान्तपुल्लिङ्गे स्यूतः स्यूतेन, कण्डोलः कण्डोलेन, रामः रामेन, श्रीनिवासः श्रीनिवासेन, बालकः बालकेन इति रूपं भवति। अनन्तरम् इकारान्तः भवति चेत् कविना, हरिः भवति हरिणा इति रूपं भवति। उकारान्तः भवति गुरुणा, गुरुः गुरुणा भवति, उकारान्तः गुरुणा भवति अथवा कविना भवति। अनन्तरम् अत्र स्यूतेन दण्डेन इति भवति अकारान्तः, वयं दृष्टवन्तः। अनन्तरं स्त्रीलिङ्गे पुनः रमा रमया भवति, स्थालिका स्थालिकया, मापिका मापिकया, पत्रिका पत्रिकया इति रूपं भवति, माला मालया, चुरिका चुरिकया। अनन्तरम् अत्र ह्रस्व इकार दीर्घ, पुनः दीर्घ एव अधिकप्राधान्यं, दीर्घ दीर्घ भवति, नदी नदी भवति चेत् किं भवति? नद्या, कूपी कूप्या, घटी घट्या, घट्या समयं जानामि, तादृशमेव ह्रस्व भवति चेत् मती मत्या, मती मत्या। अनन्तरं धेनुः धेन्वा, धेनुः धेन्वा। अनन्तरं नपुंसकलिङ्गे
अकारान्तः भवति चेत् पुल्लिङ्गवत् भवति पुल्लिङ्गवत् वनं वनेन पुष्पं पुष्पेण इति रूपं भवति पत्रं पत्रेण इति रूपं भवति अनन्तरम् अत्र दधि अस्ति दधि नपुंसकलिङ्गम् इकारान्तः दधि दध्ना दधि दध्ना दध्ना वयं नवनीतनिर्माणं कुर्मः दधि अस्ति दध्ना तक्रं भवति दध्ना नवनीतं भवति दध्ना अन्य किमपि भवति अस्तु दधि दध्ना मधु मधुना मधु उकारान्त नपुंसकलिङ्गपदं मधु मधुना अस्तु इदानीं सर्वम् एकवचने न भवति बहुवचनरूपाणि अपि भवन्ति अतः पुनः तत्र वयं पश्यामः स्यूतेन आनयामि स्यूतैः आनयामि बहु अधिक अत्र फलानि सन्ति चेत् एकस्यूतः पर्याप्तः भवति अतः स्यूतेन आनयामि अथवा स्यूतैः आनयामि शिलाखण्डे सुधाखण्डेन शिलाखण्डः मास्तु वयं यं कमपि न ताडयामः सुधाखण्डेन लिखामि सुधाखण्डैः लिखामि सुधाखण्डेन लिखामि अनन्तरम् अन्य एक वर्णसुधाखण्डं स्वीकरोमि अन्य एक वर्णसुधाखण्डं स्वीकरोमि लिखामि अतः सुधाखण्डैः लिखामि कण्डोलैः कण्डोलेन अहं वस्तूनि आनयामि बहूनि वस्तूनि सन्ति अतः कण्डोलैः आनयामि अतः अनन्तरं रामेण रामैः पुरुषेण पुरुषैः बालकेन बालकैः इति श्रूयते अनन्तरम् अत्र कविः कविना सह महाराजः भाषणं करोति किन्तु बहवः कवयः सन्ति चेत् कविभिः सह कविभिः भवति बहुवचने कविशब्दः कविभिः तृतीयाविभक्तिमध्ये बहुवचने कविभिः भवति तादृशम् इकारान्तः सर्वं कविभिः कपि भवति कपिभिः कपि इत्युक्ते कपिः वानरः मुनिः मुनिभिः मुनिः मुनिभिः मुनिना मुनिना सह भाषणं करोति मुनिभिः सह भाषणं करोति अनन्तरं हरिणा हरिभिः गुरुणा गुरुभिः गुरुणा सह गच्छति गुरुभिः सह गच्छति बालकः गुरुणा गुरुभिः अनन्तरम् अत्र आकारान्तस्त्रीलिङ्गे रमा रमया रमया सह भाषणं करोति रमाभिः सह भाषणं करोति सहोदरी यस् रमा के रमापि रमा इति रमा भवति चेत् रमाभिः अस्तु अनन्तरं स्थालिकाः सन्ति स्थालिकया परिवेशयामि स्थालिकाभिः परिवेशयामि केवलम् एकस्थालिका न पर्याप्ता स्थालिकाभिः परिवेशयति स्थालिका अन्य किमपि भवतु अन्य किम् अत्र कारान्ते पत्रिका पत्रिकाभिः पत्रिका पत्रिकया पत्रिकाभिः मापिका मापिकया मापिकाभिः इति काभिः इति श्रूयते स्त्रीलिङ्गे आकारान्तस्त्रीलिङ्गे समानमेव अत्र ईकारान्तेपि नद्या नदीभिः नद्या नदीभिः कूप्या कूपीभिः एका कूपी पर्याप्ता कूपीभिः अहं क्षीरम् आनयामि मतिः मतिभिः मत्या मतिभिः ह्रस्वं भवति मतिः ह्रस्वम् अतः मतिभिः बिः बिः योजनीयं देन्वा धेनुभिः देन्वा धेनुभिः उकारान्त स्त्रीलिङ्गे बहुवचनरूपाणि बिः बिः योजयामः अनन्तरम् अत्र अकारान्त ज्ञानेन ज्ञानैः पात्रेण पात्रैः पुल्लिङ्गवत् भवति अकारान्ते पात्रेण पात्रैः पुष्पेण पुष्पैः पुष्पेण अलङ्करोमि पुष्पैः पूजयामि
पुष्पैः पूजय अर्चकः पुष्पैः पूजयति अनन्तरं दध्ना दधिभिः दधि दध्ना एक दधि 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 अतः दधि दधिनि दधीनि दधिभिः अत्र नवनीतनिर्माणं चलति अनन्तरं मधुना मधुभिः अत्रापि बिः बिः भवति अस्तु एकवारं पुनः पुनः वयं पठामः चेत् एतत् सर्वं सम्यक् भवति अनन्तरम् अत्र कण्ठस्थीयं करणीयमिति न पुनः पुनः वाक्यदृष्ट्या वयम् अभ्यासं कुर्मः चेत् बहु सम्यक् भवति अस्तु अनन्तरं वयं किञ्चित् अग्रे गच्छामः अव्ययानां विषये अव्ययानि पूर्वमपि अहम् उक्तवान् यद् न व्येति तद् अव्ययं तस्य पदरूपपरिवर्तनं न भवति एकवचनेपि रूपं समानरूपं बहुवचने समानरूपं द्विवचने समानरूपं प्रथमाविभक्तिमध्ये समानरूपं सप्तमीविभक्तिमध्ये समानरूपं पञ्चमीविभक्तिमध्ये सर्वं समानं सर्वपदानि अव्ययानि भवन्ति महान् सन्तोषः भवति किन्तु तादृशं नास्ति तत् किं कुर्मः अत्र एकरूपमेव भवति इति कारणात् अव्ययानि इति अव्ययानि अपि पदानि एव अनन्तरम् अत्र केचन अव्ययः अस्माकं ज्ञाने अस्ति गृहस्य अन्तः दूरदर्शनम् अस्ति अन्तः एक अव्ययं गृहाणाम् अन्तः सर्वम् अन्तः एव भवति अनन्तरं बहिः गृहात् बहिः पादरक्षा अस्ति गृहात् बहिः पादरक्षा अस्ति बहिः एक अव्ययं सर्वदा बहिः एव भवति अन्तः अन्तः एव भवति अनन्तरं दिवा सर्वदा दिवा एव भवति तस्य अपि अन्यरूपं न भवति दिवा अनन्तरम् अलं पर्याप्तम् अर्थे अलं एतत् सर्वं किमर्थम् अन्य बहु वयं ज्ञातवन्तः अपि शिबिरेषु अत्र तत्र अन्यत्र कुत्र एतत् सर्वम् अव्ययमेव अत्र अस्ति बालकः अत्र अस्ति वृक्षः तत्र अस्ति अत्र तत्र वृक्षः तत्र अस्ति वृक्षाः तत्र सन्ति तत्र एव भवति तत्र अपि अव्ययम् अनन्तरं कुत्र कथं किमर्थं सर्वम् अव्ययं परिवर्तनं न भवति अनन्तरम् अन्य पठित्वा खादित्वा तदपि प्रत्ययान्ताव्ययानि भवन्ति पठित्वा बालकः पठित्वा गच्छति बालिकाः पठित्वा गच्छन्ति पठित्वा समानं भवति पठित्वा तदपि खादित्वा अनन्तरं पठितुं गन्तुम् इच्छति क्रीडितुं तुमुन् अपि एक अव्ययम् इत्युक्ते तस्य प्रथमाविभक्ति द्वितीयाविभक्ति यत्र कुत्रापि एकवचनं बहुवचनं वचनकारणात् परिवर्तनं रूपपरिवर्तनं न भवति अनन्तरं विभक्तिकारणात् रूपपरिवर्तनं न भवति अस्तु ईदृशविषयाः अत्र अन्य केचन अपि सन्ति वयं च इति एव बालकः एव क्रीडति अहम् अहं रोटिकामेव खादामि एव इति माता वदति सम्यक् पठतु इति अपि एक अव्ययम् इति च अतः वृष्टिः भवति अतः अहं छत्रं नयामि अतः एतत् सर्वम् अव्ययपदानि अत्र पुस्तके दत्तानि अन्यपदानि अपि सन्ति इदानीं किमर्थम् अहम् उक्तवान् सम्यक् कथम् अस्ति वर्गः सम्यक् अस्ति चित्रं कथम् अस्ति सम्यक् सर्वदा अहं पठामि सर्वदा अपि समानम् एक अव्ययं सर्वदा सर्वत्र अनन्तरं केचन अव्ययपदानां विषये किञ्चित् ज्ञानं वयं दृष्टवन्तः अत्र शिबिरेषु चेत् धनम् अस्ति चेत् क्रीणातु धनम् आवश्यकं किन्तु धनं नास्ति चेत् अहं कार्यानं क्रीणामि चेत् ज्वरः अस्ति चेत् विद्यालयं न गच्छतु किन्तु ज्वरः नास्ति चेत् विद्यालयं गच्छतु ज्वरः अस्ति चेत् बुभुक्षा अस्ति चेत् अहं खादामि नो चेत् अहं किमर्थं खादामि न खादामि लोकयानम् अस्ति चेत् अहं गच्छामि इदानीं कोरोना कारणात् लोकयानानि न सन्ति अतः न गच्छामि अतः अपि एक अव्ययम्
चेत् लोकयानम् अस्ति चेत् अहं गच्छामि इति चेत् सम्यक् अभ्यासं करोति चेत् मुखे संस्कृतं भवति। अभ्यासं न करोति चेत् मुखे संस्कृतं न भवति। केवलं संस्कृतं यत्किमपि भवतु अभ्यासेन एव सिद्धिः भवति, नो चेत् न भवति। अतः चेत् वृष्टिः भवति चेत् अहं छत्रं नयामि। अनन्तरं पुस्तकम् अस्ति चेत् अहं पठामि, पुस्तकं नास्ति इदानीं किं करोमि, न पठामि। चेत् फलानि सन्ति चेत् अहं खादामि चेत्। अन्य एकः अस्ति अत्र पुस्तके यदा तदा युगलं, यदा भवति तदा भवति। यदा वृष्टिः भवति तदा अहं छत्रं नयामि। यदा मन्दिरे विशेषपूजा भवति तदा अहं गच्छामि। यदा तदा यदा बालकः विद्यालयतः आगच्छति तदा माता गृहे एव भवति। यदा तदा यदा सूर्योदयः भवति तदा कमलं विकसति। यदा ज्वरः भवति तदा अहं गुलिकां खादामि, अन्यसमयेषु न खादामि। यदा तदा अनन्तरं यदि तर्हि, यदि वृष्टिः भवति तर्हि अहं छत्रं नयामि। अन्यरीत्या एव वदामः। यदि वृष्टिः भवति तर्हि अहं छत्रं नयामि। यदि कार्यालयः भवति तर्हि अहं कार्यालयं गच्छामि। विरामदिनेषु कार्यालयः न भवति, अतः अहं कार्यालयं न गच्छामि। किन्तु यदि कार्यालयः भवति तर्हि अहं कार्यालयं गच्छामि। यदि परीक्षा भवति तर्हि बालकः सम्यक् पठति। यदि बुभुक्षा भवति तर्हि अहं खादामि। यदि पिपासा भवति तर्हि अहं पिबामि। यदि समयः अस्ति तर्हि अहं भवतः गृहम् आगच्छामि। यदि तर्हि अनन्तरम् अत्र अन्य किं दत्तमस्ति, यावत् तावत्, यावत् जलं समुद्रे अस्ति तावत् जलं तडागे न भवति। यावत् धनं वित्तकोशे अस्ति तावत् धनं मम गृहे नास्ति। एकः पण्डितः यावत् संस्कृतं वदति तावत् अहं न वदामि। तस्य यावत् ज्ञानम् अस्ति तावत् मयि नास्ति। यावत् तावत् स्पष्टम्? अनन्तरं स्वर्णमस्ति, अनन्तरं रजतम् अस्ति। स्वर्णस्य यावत् मूल्यं तावत् रजतस्य नास्ति। यावत् तावत्, यावत् दूरम् अस्ति कोवै नगरं चेन्नैतः यावत् दूरम् अस्ति तावत् तिरुवळ्ळूर् नगरं नास्ति। तिरुवळ्ळूर् नगरं समीपे अस्ति, तावत् दूरं नास्ति। यावत् अस्ति यावत् तावत्। अनन्तरं यथा तथा, यथा राजा तथा प्रजा इति सामान्यतया यथा यथा शिक्षकः वदति तथा छात्रः करोति। शिक्षकः वदति अभ्यासं करोतु इति, छात्रः अपि करोति। यथा यथा शिक्षकः वदति तथा छात्रः करोति। यथा माता रुचिकरं पाकं करोति तथा पुत्री अपि करोति। पुत्री अपि रुचिकरं पाकं करोति। यथा तथा, यथा पद्मासुब्रह्मण्यं नृत्यति तथा मम पुत्री अपि नृत्यति। यथा विराट् कोहली क्रीडति तथा मम पुत्रः अपि क्रीडति, अथवा तथा मम पुत्रः न क्रीडति इति। यथा तथा अत्र मैनर्। यदा तदा कालसूचना। यदा 11:15 भवति तदा ज़ूम् वर्गः भवति। यदा तदा कालविषयः।
यदा मन्दिरे आरती भवति तदा अहं गच्छामि तत्र यथा मन्दिरे पूजां कुर्वन्ति तथा अहं गृहे कर्तुं न शक्नोमि। तत्तु विशेषरीत्या तत्र पूजा भवति। यथा एका माता गायति तथा अहं न गायामि। यथा सा गायति तथा अहं गायामि वा? न, तथा अहं न गायामि, अहं गायकः न। यथा गायिका गायति तथा अथवा गायकः गायति तथा अहं न गायामि, किन्तु यदा गायकः गायति तदा अहं तत्र गच्छामि, सभामण्डपं गच्छामि, उपविशामि, शृणोमि। यदा तदा यथा तथा, यद्यपि तथापि, यद्यपि बुभुक्षा अस्ति तथापि मम पत्नी न खादति। कारणम् अद्य उपवासदिनम्, अद्य एकादशीदिनं। यद्यपि बुभुक्षा अस्ति तथापि न खादति। परीक्षा अस्ति, यद्यपि परीक्षा अस्ति तथापि बालकः क्रीडति, न पठति। यद्यपि तथापि, यद्यपि मम ज्वरः अस्ति तथापि अहं सूच्य औषधं न स्वीकरोमि। वैद्यः वदति सूच्य औषधं स्वीकरोतु। यद्यपि मम ज्वरः अस्ति तथापि अहं सूच्य औषधं न स्वीकरोमि। यद्यपि यानानि न गच्छन्ति तथापि जनाः पादाभ्यां गच्छन्ति एव। यद्यपि तथापि, यद्यपि बहिः न गच्छतु इति सूचना अस्ति तथापि जनाः बहिः गच्छन्ति। यद्यपि मुख चर्म धृत्वा एव बहिः गच्छतु इति सूचना तथापि जनाः न धरन्ति, बहिः गच्छन्ति इति। यद्यपि तथापि एकैकं वाक्यं वयं वदामः चेत् अभ्यासः भवति। केवलं पुस्तके यद्यपि तथापि न, वाक्यं वदन्तु, पुनः पुनः वाक्यं वदन्तु। तन्निमित्तम् अस्माकम् एतत् सर्वं वीडियोस् सन्ति, चलनचित्रमुद्रणं सर्वम् एकवारं पुनः पुनः शृण्वन्तु, सर्वं भवति। अस्तु, यावन्तः अत्र सन्ति वयं दृष्टवन्तः। वयं अग्रे गच्छामः चेत् अग्रे व्यावहारिकशब्दाः, व्यावहारिकशब्दाः एतस्मिन् पाठे व्यावहारिकशब्दाः भवनविषये अस्ति। गृहं, भवनं, प्रासादः इत्युक्ते राजभवनम्, अनन्तरं भोजनप्रकोष्ठः निश्चयेन आवश्यकं, भोजनप्रकोष्ठः, शौचालयः तदपि आवश्यकं, शौचालयः आवश्यकः, शौचालयः आवश्यकः। गृहे स्तम्भः भवति, स्तम्भः, कूपः, गृहात् बहिः कूपः भवति, कूपः, अत्र जलं भवति, कूपः, अट्टः, उपरि एकः अट्टः भवति, अनन्तरम् उपरि तस्य उपरि एकः अट्टः भवति, अट्टस्य उपरि अट्टः भवति, अट्टः, अनन्तरं छद्दिः भवति। ग्रामे कुटीरमस्ति चेत् उपरि छद्दिः भवति, गृहस्य उपरि छद्दिः भवति। अनन्तरम् अत्र वृत्तिः, पाकशाला, यत्र पाकं करोति तद् पाकशाला, यत्र भोजनं करोति भोजनशाला। अनन्तरं देहली, देहली इत्युक्ते द्वारमस्ति, बहिः अन्तः द्वयोः मध्ये यदस्ति तदेव देहली। अतः एव अस्माकं देहलीनगरं, भारतस्य प्रवेशः तत्र भवति इति कारणं देहली। देहली मध्ये वयं दीपं स्थापयामः चेत् दीपः बहिः अपि प्रकाशं यच्छति, अन्तः अपि प्रकाशं यच्छति। देहल्यां वयं दीपं स्थापयामः। पूजागृहं, द्वारं, द्वारं तु आवश्यकं, नो चेत् चोरः अन्तः आगच्छन्ति। द्वारम्, अनन्तरं वातायनं, वायुः आगमनं, वातायनमपि भवति, प्रकोष्ठः भवति, निश्चयेन एकं द्वारं भवति, अनन्तरम् एकं वातायनं भवति। अनन्तरं सोपानम्, उपरि गन्तव्यं चेत् सोपानम् आवश्यकं, सोपानं विना कथं, कूर्दनं कृत्वा उपरि गन्तुं न शक्नुमः, सोपानम्। अनन्तरं मुखद्वारं, तोरणम् इति सर्वं पदानि सन्ति। अत्र बोधनविषये किमपि नास्ति, भवन्तः पठन्तु। प्रहेलिका, वयं जानीमः प्रहेलिका पज़ल्, अहं पठामि, न तस्य आदिः
न तस्यान्तः मध्ये यः तस्य तिष्ठति तवाप्यस्ति ममाप्यस्ति यदि जानासि तद् वद पुनः एकवारं पठामि न तस्यादिः न तस्यान्तः मध्ये यः तस्य तिष्ठति तवापि अस्ति तवाप्यस्ति ममापि अस्ति यदि जानासि तद् वद न तस्य आदि न तस्य अन्तः अनन्तरं तवापि भवतः अपि अस्ति ममापि अस्ति तस्य तिष्ठति सर्वं मध्ये तिष्ठति किञ्चित् ईदृशं पठामः चेत् अवगमनं न भवति अतः अन्यरीत्या पठनीयं यत् औट् आफ् बाक्स् इति वदति किल तादृशं न तस्य आदिः इत्युक्ते नकारः तस्य आदिः न तस्य अन्तः नकारः तस्य अन्तः एकपदं पदस्य आरम्भाक्षरं नकारः पदस्य अन्तिम अक्षरं नकारः मध्ये यः मध्ये यकारः न य न तत्र एव अत्र मिलति तिष्ठति तवापि अस्ति नयनं नेत्रं तवापि अस्ति भवतः अपि नेत्रमस्ति मम अपि अस्ति यदि जानासि तद् वद नयनम् अत्र नयन भवति नयन नयनं प्रातिपदिकरूपं नय पदं भवति चेत् नयनम् अस्तु अनन्तरं सङ्ग्राह्यविषयाः अत्र लक्ष्मीः स्तुतिः लक्ष्मीः यद्यपि दीर्घः अस्ति तथापि विसर्गः भवति तथापि तत्र विसर्गः भवति लक्ष्मीः श्लोकद्वयमस्ति पठामः नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते एतत् सर्वं श्लोकरीत्या पठनीयं मम सामर्थ्यं नास्ति अत्र महिलाः पठन्तु अथवा गायिकाः पठन्तु अत्र ध्वनिमुद्रणं स्थापयन्तु अन्येषां लाभाय अपि भवति नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते नमोस्तुते भवत्याः कृते नमः अनन्तरं महालक्ष्मी ह्रस्वमस्ति केन कारणेन सम्बोधने ह्रस्वः भवति दीर्घः पदं सरस्वती सरस्वती पूर्वं वयं दृष्टवन्तः महालक्ष्मी अनन्तरं सा नमस्ते अस्तु पुनः पुनः नमस्ते वदति महामाये सा महामाया माया माये संबोधने माया माये उमा उमे महामाये श्रीपीठे श्रीपीठम ईश्वरपीठम श्रीपीठे सुरपूजिते सर्वं श्रीपीठा श्रीपीठे महामाया महामाये सुरपूजिता सुर इत्युक्ते देवाः सुराः असुराः सुराः ते अपि पूजनं कुर्वन्ति तादृशी देवी सुरपूजिते सुरपूजिता सुरपूजिते संबोधने शङ्ख चक्र गदा हस्ते त्रयमपि भवति शङ्खः भवति चक्रं भवति अनन्तरं गदा अपि भवति हस्ते महालक्ष्मी भवति तु महालक्ष्मी नमोस्तुते अस्तु अनन्तरम् अन्य एकः श्लोकः अस्ति पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मात महालक्ष्मी नमोस्तुते पद्मासनस्थिते देवी अत्र देवी संबोधनं देवी एव देवी हे देवी पद्मासनस्थिते भवती कुत्र उपविशति पद्मासने उपविशति लक्ष्मी तु पद्मासने उपविशति तस्याः आसनं पद्मं पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी विष्णुः परब्रह्मस्वरूपी विष्णुः परब्रह्मस्वरूपी विष्णुपत्नी परब्रह्मस्वरूपिणी मंत्री मंत्रिणी विद्यार्थी विद्यार्थिनी तादृशरूपं भवति अतः परब्रह्मस्वरूपिणी भवत्याः रूपं भवति परब्रह्म एव रूपवती परमेशी परमेशी अत्र संबोधनं परमेशी लक्ष्मी परमेशी
परमेशः परमेशः इत्युक्ते विष्णुः परमेश्वरः शिवः परमेशः विष्णुः विष्णुपत्नी परमेशी परमेशी पदम् अत्र सम्बोधने ह्रस्वमस्ति परमेशी ये विष्णुपत्नी परमेशी जगन्माता जगतः माता जगन्माता महालक्ष्मी महालक्ष्मी नमोस्तुते नमस्कारः स्पष्टम् इतः परं यदा वयं श्लोकं वदामः किञ्चित् अर्थावगमनं भवति इति कारणात् मनसि सन्तोषः भवति अनन्तरं संस्कृतवाङ्मयपरिचयः संस्कृतवाङ्मय इत्युक्ते काव्यं ये सर्वं वाङ्मयं लिटरेचर्